श्रीमान् वेङ्कटनाथार्य कवितार्किकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानाम् अयग्रीवमुपास्महे सन्तः श्रीरङ्गपृथ्वीशरणत्राणशेखराः जयन्तीभुवनत्राणपदपङ्कजरेणवः सन्तः श्रीरङ्गपृथ्वीशरणत्राणशेखराः जयन्तीभुवनत्राणपदपङ्कजरेणवः वरदाय परं नमोऽस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजां यदुपज्ञमशेषतः पृथिव्यां प्रतितो राघवः पादुकाप्रभावः वरदाय परं नमोऽस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजां यदुपज्ञमशेषतः पृथिव्यां प्रतितो राघवः पादुकाप्रभावः वर्णस्तोमैर्वकुलसुमनो वासनामुद्वहन्तीम् आम्नायानां प्रकृतिमपरां संहितां दृष्टवन्तं पादे नित्यप्रणिहितधियं पादुके रङ्गभर्तुः त्वन्नामानं मुनिमिह भजे त्वामहं स्तोतुकामः दिव्यस्थानात् त्वमिव जगतीं पादुके गाहमाना पादन्यासं प्रथममनगा वारधि यत्र चक्रे योगक्षेमं सकलजगतां त्वय्यधीनं सजानन् वाचं दिव्यां दिशतु वसुधा श्रोत्रजन्मा मुनिर्मे नीचेऽपि हन्त मम मूर्धनि निर्विशेषं तुङ्गेऽपि यन्निविशते निगमोत्तमाङ्गे प्राचेदसप्रभृतिभिः प्रथमोपगीतं स्तोष्यामि रङ्गपदिपादुकयोर्युगं तत् दत्ते मुकुन्दमणिपादुकयोर्निवेशात् वल्मीकसम्भवगिरा समदां ममोक्तिः गङ्गाप्रवाहपतितस्य ख्यानिवस्यात् रत्योदकस्य यमुना सलिलात् विशेषः विज्ञापयामि किमपि प्रतिपन्नभीतिः प्रागेव रङ्गपदि विभ्रमपादुके त्वां व्यङ्क्तुं क्षमा सदसति विगताभ्यसूयाः सन्तस्पृशन्तु सदयै हृदयै स्तुतिं ते अश्रद्धधानमपि नन्वधुना स्वकीये स्तोत्रे नियोजयसि मां मणिपादुके त्वं देवप्रमाणमिह रङ्गपतिस्तदा त्वे तस्यैव देवि पदपङ्कजयोर्यथा त्वं यदाधारं विश्वं गतिरपि च यस्तस्य परमा तमप्येकादत्से दिशश्च गतिं तस्य रुचिरां कथं सा कंसारेः द्रुहिणहर दुर्बोधमहिमा कवीनां क्षुद्राणां त्वमसि मणिपादुस्तुतिपदं श्रुतप्रज्ञासम्पन् महितमहिमानः कति स्तुवन्ति त्वां सन्तः श्रुतिकुहरकण्ठूहरगिरः अहं त्वल्पस्तद्वत् यदिह बहु जल्पामि तदपि त्वदायत्तं रङ्गक्षितिरमणपादावणिविदुः यदेष स्तौमि त्वां त्रियुगच्चरणत्रायिनि ततो महिम्नः काहानिस्तव मम तु सम्पन्निरवधिः शुनालीडा कामं भवतु सुरसिन्धुर्भगवती तदेषा किं भूता सतु सपदि सन्तापरहितः मिदप्रेक्षालापक्षणपरिणमत्पञ्चशपथा मदुक्तिस्त्वय्येषा महितकविसम्भ्रम्भविषये न कस्येयं हास्या हरिचरणदात्री क्षितितले मुहुर्वाद्यादूते मुखपवनविस्फूर्जितमिव निस्सन्देहनिजापकर्षविषयोत्कर्षोऽपि हर्षोदय प्रत्यूढक्रमभक्तिवैभवभवत् वैयात्यवाचालितः रङ्गाधीशपदत्रवर्णनकृता अम्बैर्निकुम्बैर्गिरां नर्मस्वादिषु वेङ्कटेश्वरकवि नासीरमासीतति रङ्गक्ष्मापतिरत्नपातु पातु भवतीं दुष्टुशतो मे जवात् जृम्बन्दां भवतीयसिञ्जितसुधा सन्दोहसन्देहताः श्लाघाकूर्णितचन्द्रशेखरजटा जङ्गालगङ्गापयः त्रासोद्देशविशृङ्खलप्रसरणोत्सिक्ताः स्वयं सूक्तयः हिमवन्नलसेतुमध्यभाजां भरदार्प्यर्चितपादुकावतंसः अधपोदनधर्मदःकवीनाम् अखिलेष्वस्मि मनोरथेष्वबाह्यः अनितं प्रथमस्य शब्दराशेः अपदं रङ्गधुरीनपादुके त्वां कदभीतिरभीष्टुवन् विमोहात्
परिहासेन विनोदयामि नाथं वृद्धिभिर्बहुविधाभिराश्रिता वेङ्कटेश्वरकवे सरस्वती अद्य रङ्गपतिरत्नपादुके नर्तकीव भवतीं निषेवताम् अपारकरुणाम्बुदेः तव खलु प्रसादादहं विधातुमपि शक्नुयां शतसहस्रिकां संहितां तदापि हरिपादुके तव गुणौघलेशस्थितेः उदाहृदीर्यं भवेत् इति मितापि युक्ता स्तुतिः अनुकृतनिजनादां सुक्तिमापादयन्ति मनसि वचसि च त्वं सावधाना ममस्याः निशमेदि यदासौ निद्रया दूरमुक्तः परिषदि सह लक्ष्म्या पादुके रङ्गनाथः त्वयि विहिता सुधिरेषा पदरक्षणि भवति रङ्गनाथपदे तदुपरि कृता सपर्या नमतामिव नाकिनां शिरसि त्वयि विहिता सुधिरेषा पदरक्षिणि भवति रङ्गनाथपदे तदुपरि कृता सपर्या नमतामिव नागिनां शिरसि श्री वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे प्रस्तावपद्धति प्रथमा समाख्यापद्धति वन्दे विष्णुपदासक्तं तं ऋषिं तां च पादुकां यदार्था षडजित्संज्ञा मच्चित्तविजयात्ययोः वन्दे विष्णुपदासक्तं तं ऋषिं तां च पादुकां यदार्था षडजित्संज्ञा मच्चित्तविजयात्ययोः द्रविडोपनिषत् निवेशशून्यान् अपि लक्ष्मीरमणाय रोचयिष्यन् द्रवमा विशति स्म पादुकात्मा षडगोपस्वयमेव माननीयः नियतं मणिपादुके ददानः समुनिस्ते षडगोप इत्यभिज्ञां तदुपाश्रितपादजातवंश प्रतिपत्यै परमा तथानरूपं मुनिना मणिपादुके त्वया च प्रतिताभ्यां षडगोपसंज्ञयैव द्वितयं सकलोपजीव्यमासीत् प्रथमेन श्रुतिरन्यतस्तदर्थः आकर्ण्य कर्णामृतमात्मवन्तः गाता सहस्रं षटकोपसूरेः मञ्जुप्रणादा मणिपादुके त्वां तदेकनामानुस्मरन्ति यः सप्तपर्वव्यवतानतुङ्गां शेषत्वकाष्ठामभजन्मुरारेः तस्याभिनामोद्वहनात्वयासौ लघूकृतोऽभूत् षडगोपसूरिः शय्यात्मना मधुरिपोरसि शेषभूता पादाश्रयेण च पुनः द्विगुणीकृतं तत् भूयोऽपि भागवतशेषतया तदेव व्यङ्क्तुं पदावनिषठारिपदं बिभर्षि पद्येन देवि षडगोपमुनिस्तवासीत् तस्याभिनामवहनान् मणिपादुके त्वं शेषी बभूव यवयोरपि शेषसायी शेषं त्वशेषमपि शेषपदे स्थितं वः विन्ध्यस्तम्भात् अविहतगतेर्विश्वगाच्छान्दसिन्धोः कुम्भीसूनो असुरगबलग्रासिनस्वैरभाषा नित्यं जाता षटरिपुतनोर्निष्पतन्ती मुखात्ते प्राचीनानां श्रुतिपरिषदां पादुके पूर्वगण्या षडगोप इति समाख्या तव रङ्गधुरीनपादुके युक्ता सूते सहस्रमेवं सूक्तिः स्वयमेव यन्मया भवति षडगोप इति समाख्या तव रङ्गधुरीनपादुके युक्ता सूते सहस्रमेवं सूक्तिः स्वयमेव यन्मया भवति श्री वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे समाख्यापद्धति द्वितीया प्रभावपद्धति वन्दे तत्रङ्गनाथस्य मान्यं पादुकयोर्युगम् उन्नतानामवनतिः नतानां यत्र चोन्नतिः वन्दे तत्रङ्गनाथस्य मान्यं पादुकयोर्युगम् उन्नतानामवनतिः नतानां यत्र चोन्नतिः निःशेषमम्बरतलम् इति पत्रिका स्यात् सप्तार्णवी इति समेत्य मषी भवित्री वक्ता सहस्रवदनः पुरुषस्वयं चेत् लिख्येदरङ्गपतिपादुकयोर्प्रभावः वेदोपब्रह्मणकुतूहलिना निबद्धं विश्वम्भरा श्रुतिभवेन महर्षिणा यत् व्यासेन यच्च मधुसूदनपादरक्षे द्वे चक्षुषी त्वदनुभावमवेक्षितुं नः प्रत्यक्षयन्ति परिशुद्धधियो यथावत् रामायणे रघुपुरन्दरपादरक्षे शश्वत्प्रपञ्चितमिदं परयैव वृत्त्या संक्षेपविस्तरदशासु तवानुभावं
अल्पश्रुतैरपि जनै अनुमीयसे त्वं रङ्गेशपादु नियतं निगमोपगीता सारं तदर्थमुपब्रह्मयितुं प्रणीतं रामायणं तव महिम्नि यतः प्रमाणं तिष्ठन्तु श्रुतयः तदोपि महितं जागर्ति तत्पादुके तत्तातृक्प्रतनाय तावकगुणग्रामाय रामायणं यस्यासीदरविन्दसम्भववधू मञ्जीरसिञ्चारव स्पर्तादुत्तरपादपत्तपणितिः वल्मीकजन्मा कविः भक्तिप्रह्वपुरप्रभजनजठा वाटीसनीटस्फुरत् चूडारक्वदवासना परिमलस्थाने स्तुमः पादुके रङ्गक्षोणिभृतङ्घ्रिपद्मयुगळि पूर्णप्रपत्ते फलं निश्चिन्वन्ति विपश्चितः शमदन नित्यं यदुत्तं सनं माधर्माधव पादुके तव गुणान् कस्तोतुमस्तो गतीः कोटीरेषु यदर्पणप्रणयिनां सेवाक्षणे स्वर्गिणाम् अन्योन्यं क्षिपताम् अहं प्रथमिका सम्मर्दकोलाहलं विश्वक्सेन विहारवेत्रलतिका कम्पश्चिरालुम्पति योषिद्भूतदृशन्त्यपोटशकटस्तेमानि वैमानिक श्रोतस्विन्युपलम्बनानि बसीदोञ्चत्परीक्षिन्ति च दूत्यादिष्वपि दूर्वचानि पदयोर्कृत्यानि मत्वेव यत् दत्ते तत्प्रणयं तदेव चरणत्राणं वृणेरङ्गिनः वन्दे तन्मधुकैडभारिपदयोर्मित्रं पदत्रद्वयं यत्तद्भक्तिपरानतेन शिरसा यत्र क्वचित् बिभ्रति द्वित्रब्रह्मविनाटिकावधि पदव्यत्याशशङ्गाभर त्रासोत्कम्बदशा विसंस्तुलधृतिस्त्रैविष्टपाणां गणः पद्माकान्तपदान्तरङ्गविभवो दृक्तं पदत्रं भजे यद्भक्त्या नमतां त्रिविष्टपसदां चूडापदेष्वर्पितं नित्यापीदनकेन्दुदीतिथिसुधा सन्दोहमुच्चैर्वमति अन्तर्नूनम् अमान्तमन्तिकलशच्छेषा पडच्छद्मना तद्विष्णोः परमं पदत्रयुगलं त्रय्यन्तपर्यन्तकम् चिन्तातीतविभूतिकं वितरतु श्रेयांसि भूयांसि नः यद्विक्रान्तिदशा समुदितपद प्रस्यन्ति पादस्विनी सख्येनेव सदा नतस्य तनुते मौलौ स्थितं शूलिनः अम्बुन्यम्बुनिनिधेरनन्यगतिभिर्मीनैक्यद्गम्यते क्लेशेनाभिकियद्व्यलङ्गिरभसो तुङ्गैप्लवङ्गैश्वरैः विज्ञाता कियतिः पुनः क्षितिभृता मन्देन गम्भीरता किं तैकेशवपादुका गुणमहाम्बोधे तटस्था वयं पदकमलरजोभिर्वासिते रङ्गभर्तुः परिचितनिगमान्ते पादुके धारयन्तः अवदितपरिपाकं चन्द्रमुत्तं सयन्ते परिणतभुवनं तत्पद्ममध्यासते वा सकृतभिकिलमूर्ध्ना शार्गिणः पादुके त्वां मनुजमनुवहन्तं देहबन्धव्यपाये उपचरति यदार्हं देववर्गस्त्वदीयः स तु नियमितभृत्यो जोषमास्ते कृतान्तः पदसरसिजमेतत्पादुके रङ्गभर्तुः प्रतिनिधिपदवीं ते गाहते स्वेन भूम्ना तदमपरता चेत्तिष्ठतस्तस्य नित्यं कथमिव विदितार्थाः त्वां भजन्ते महान्तः श्रुतिशिरसि निगूढं कर्मणां चोदितानां त्वदवधि विनिवेशं नाधिगन्तुं क्षमानां परिहसति मुरारे पादुके बालिशानां पशुवधपरिशेषान् पण्डितो नाम यज्ञान् जनयितुमलमर्घ्यं दैत्यजित्पादरक्षे नमति महति देवे नागसिन्धोर्विशीर्णाः मुहुरहिपतिचूडा मौलिरत्नाभिघातात् परिणतलघिमानः पादसा मूर्मयस्ते पदसरस्जयोस्त्वं पादुके रङ्गभर्तुः मनसि मुनिजनानां मौलिदेशे श्रुतीनां वससि च सुकवीनां वर्तसे नित्यमेका तैतमवगतं ते शाश्वतं वैश्वरूप्यं परिसरविनतानां मूर्ध्नि दुर्वर्णपङ्क्तिं परिणमयसि शौरेः पादुके त्वं सुवर्णं कोकजनविदूरे सत्पदे लब्धवृत्तेः क्वनु खलु विदितस्ते कोऽप्यसौ धातुवातः बलिमदनविहारात् वर्धमानस्य विष्णोः अखिलमधिपदद्भिर्विक्रमै अप्रमेयः अवधिमनदि गच्छन् पापराशिर्मदीयः समजनिपदरक्षे सावधिस्त्वन्महिम्ना
तटभुवि यमुनायास्तस्तुषी यन्निवेशात् वहति निगमशाखा वैभवं नीपशाखा पदकमलमिदं तत् पादुके रङ्गभर्तुः त्वयि भजति विभूतिं पश्य शाखानुशाखां शिरसि विनिहितायां भक्तिनम्रे भवत्यां सपदि तनुभृतस्तामुन्नतिं प्राप्नुवन्ति मधुरिपुपदरक्षे यद्वशेनैव तेषाम् अनितरसुलभं तत् धाम हस्तावचेयं सकृतपि भुवनेऽस्मिन् शार्ङ्गिनः पादुके त्वाम् उपनिषदनुकल्पैरुत्तमाङ्गैर्ददानाः नरकमिव महान्तो नाकमुल्लङ्घयन्तः परिषदि निविशन्ते प्राक्तनानां गुरूणां शमदमगुणदन्तो दन्तवैदेशिकानां शरणमशरणानां मादृशां माधवस्य पदकमलमिदं ते पादुके रक्ष्यमासीत् अनुदयनितनानाम् आगमानां निदानं परिचितपदपद्मां पादुके रङ्गिणस्त्वां त्रिभुवनमहनीयां सादरं धारयन्तः निजशिरसि निलीनं देवि मन्दारमाल्यं निगमपरिमलैस्ते वासयन्तीव देवाः कनकसरितनूपे कल्पवृक्षस्य भूष्णोः पदकिसलयलग्ना पादुके मञ्जरी त्वं परिणतिमधुराणां याफलानां सवित्री वहसि निगमबृन्दैः सम्पदं षट्पदानां परिकलयसि चेन्मां पद्मवासा निषेव्ये पदकमलयुगे त्वं पादुके रङ्गभर्तुः अविदितनिगमानां नूनमस्मादृशानाम् अघटितघटनीते शक्तिराविष्कृता स्यात् श्रुतिसदशिरश्चूडा पीडे निपीडयितुं क्षमे दुरितसरितमोगान् एतान् अमोघविसर्पिणः क्रमपरिणमद्वेदः श्रेणीशिखामणिघट्टनाम् अश्रुनिततले रङ्गक्षोणिभृतो मणिपादुके जगज्जननरक्षणक्षपणसङ्गिनो रङ्गिनः पवित्रतममाद्रिये भगवतः पदत्रद्वयं शिवत्वकरणक्षम त्रिदिवसिन्धुसम्बन्धिनं प्रधाव्य चरणं निजं प्रणितदादि यत्र प्रभुः यदत्वरभुजां शिरः पदयुगं च रङ्गेशितुः नृटं घटयितुं क्षमं भवति शेषित्वतः शिरस्त्रमिदमस्तु मे तुरितसिन्धुमुष्टिन्दयं कदत्वविहति क्षमं किमपि तत्पदत्रद्वयं समुक्षिपति चेतसि स्थिरनिवेशिता तावकी मुकुन्दमणिपादुके मुहुरुपासना वासना उदर्कपरिकर्कषान् उपरि कर्वणा कर्वितान् अनर्धशतकर्भितान् अमरशम्बली विभ्रमान् गाहन्ते रङ्गक्षितिपति पदत्रायिणि सकृत् वहन्तस्त्वामन्तर्विनिहितकुचेलव्यतिकराः मदोत्तामस्तम्भेरमकरटनिर्यन्मधुजरी परिवाहप्रेङ्गद्भ्रमरमुकरां मङ्गणभुवम् अधिदैवतमापतत्सु कल्पेषु अधिकारं भजतां पितामहानाम् अभिरक्षतु रङ्गभर्तुरेषा करुणा काचन पादुकामयीनः ध्रुवमिन्द्रियनागशृङ्गला वा नरयद्वारनिवारणागला वा अनपायपदादिरोहिणी वा मम रङ्गेशविहारपादुके त्वं शरणागतसार्थवाहशीलां श्रुतिसीमन्दपदप्रसादनार्हाम् अधिरङ्गमुपास्महे मुरारेः महनीयां तपनीयपादुके त्वाम् इह ये भवतीं भजन्ति भक्त्या कृतिनः केशवपादुके नियुक्ताः कथयाम्ब तिरोहितं तृतीयं नयनं त्रीणि मुखानि वा किमेषां प्रणमन्ति न मधुवैरिपरिग्रहेषु नित्यं क्षमया त्वं मणिपादुके समेता तदपि क्षमसे न किं परेषां रषादीश्वरशेखरे निवेशं द्वितयं प्रतयन्ति रङ्गभर्तुः कतिचित् काञ्चन पादुके शरण्यम् अभयान्वितमग्रिमं करं वा भवती शेखरितं पदाम्बुजं वा भरदास्वसनेषु पादशब्दं वसुधाश्रोत्रसमुद्भवो मुनीन्द्रः पठति त्वयि पादुके ततस्त्वं नियतं रामपदात् अभिन्नभूमा मुकुटेषु निविश्य दिक्पदीनां पदमेव प्रतिपद्य दैत्यहन्तुः परिरक्षसि पादुके पदं त्वं क्वनु भिद्येद गरीयसां प्रभावः जगदामपि रक्षणे त्रयाणाम् अधिकारं मणिपादुके वहन्त्योः युवयो परिकर्मकोटिलग्नं शरणद्वन्द्वम् अवैमि रङ्गभर्तुः पदरक्षिणि वत्सलानिकामं रघुवीरस्य पदाम्बुजादपि त्वं यदसौ भरतस्त्वयांशवत्वात् ननु पुनस्तादृशम् अन्वभूद्वियोगम् अपि गम्य मुकुन्दपादुके त्वाम् अपनीतातपवारणैः शिरोभिः
अरितां पदयो दुरापमन्यै अनगच्छायमवाप्नुवन्ति भोगम् अपहाय सितासितानुपायान् अरविन्देक्षणपादुके महान्तः त्वदनन्यतया भजन्ति वृत्तिं त्वदसाधारणभोगसाभिलाषाः प्रणमन्ति न वा विधेर्विभागात् यैमे रङ्गनरेन्द्रपादुके त्वाम् उपजातमनुत्तमाङ्गमेषाम् उपयेषामभिचित्रमुत्तमाङ्गं तव केशवपादुके प्रभावो मम दुष्कर्म च नन्वनन्दसारे नियमेन तदापि पश्चिमस्य प्रथमेनैव पराभवं प्रतीमः अस्त्रभूषणतयैव केवलं विश्वमेतत् अखिलं बिभर्ति यः अक्लमेन मणिपादुके त्वया शोभिशेखरतयैव धार्यते रामपादसहधर्मचारिणीं पादुके निखिलपादकच्चितं त्वाम् अशेषजगदामधीश्वरीं भावयामि भरदादिदेवतां चूडाकपालविधिशङ्गदोषं विमोचयिष्यन्निव विष्णुपद्याः कृतादरः केशवपादरक्षे बिभर्तिपालेन्दुविभूषणस्त्वां त्वयैव नित्यं मणिपादरक्षे राजन्वदी सृष्टिरियं प्रजानां स्त्रीराज्यदोषप्रशमाय नूनं निर्दिश्यसे नादविशेषणेन बिभर्षि नित्यं मणिपादुके त्वं विश्वम्भरं धाम निजेन भूम्ना तवानुभावश्चुलकीकृतोऽयं भक्तैरजस्रं भवतीं ददानैः परस्य पुंसः पदसन्निकर्षे तुल्याधिकारा मणिपादुके त्वाम् उत्तंसयन्ति स्वयमुत्तमाङ्गैः शेषासमं शेषगरुत्मदात्याः मुकुन्दपादाम्बुजधारिणी त्वां मोहादनुतं सयदां जनानां मूर्ध्नि स्थिता दुर्लिभयो भवन्ति प्रशस्तवर्णा वलयस्तदीयाः भूमिश्रुतीनां भुवनस्य धात्री गुणैरनन्ता विपुला विभूत्या स्थिरा स्वयं पालयितुं क्षमानः सर्वं सहा शौरिपदावनित्वं स्थैर्यं कुलक्षोणिभृदां विदत्से शेषादयस्त्वां शिरसा वहन्ति पदप्रसूदा परमस्य पुंसः पृथ्वीमहिम्ना मणिपादुके त्वं दैत्यादिवानां बलीनां किरीडा निक्षेपनं ते यदिनाभ्यनन्दन् रङ्गेशपादावनिरङ्गधाम्नः शोभानतां प्राप्य वहन्त्यमी त्वां शेषो गरुत्मान् मणिपादपीडी त्वं चेति पादावनि विश्वमान्याः तुल्याधिकारा यदि किन्नु सन्तः त्वामेव नित्यं शिरसा वहन्ति परस्य पुंसः परमं पदं तत् बिभर्षि नित्यं मणिपादुके त्वम् अन्यादृशां व्योमसदां पदानि त्वय्या यदन्ते यदितं न चित्रं पादौ मुरारे शरणं प्रजानां तयोस्तदेवासि पदावनि त्वं शरण्यतायाः त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेखा अन्येषु पद्मा कमलासनाद्यैः अङ्गेषु रङ्गादिपदे श्रुतेषु पदावनि त्वामधिगम्य जातं पदं मुरारेः अदितैव नः सनं क्षणं सरोजेक्षणपादुके यत्कृतादरः किं कुरुते भवत्याः अकिञ्चनस्याभिभवन्ति शीघ्रं भ्रूकिङ्गरास्तस्य पुरन्दरात्याः वहन्ति ये माधवपादुके त्वाम् उह्यन्ते ये ते दिवि निर्विघाताः अंसेन नित्यं शरदप्रभासा कैलासगौरेण ककुत्मता वा रुद्रं श्रुतो देवगणस्य रुद्रः पद्मासनं सोऽपि च पद्मनाभं सत्त्वामनन्तो न पुनस्त्वमन्यं कयेष पादावनि ते प्रभावः परस्य धाम्नः प्रतिपादनार्हां वदन्ति विद्या मणिपादुके त्वां यदस्तवैवादिकमे प्रजानां दूरीभवत्युत्तरपूर्वमंहः धन्या मुकुन्दस्य पदानुषङ्गात् धनीयता येन समर्चिता त्वं वासस्तदियो मणिपादरक्षे लक्ष्म्या अलकामपि अदरीकरोति पदेन विष्णो किमुदेतरेषां विसृज्य शङ्गं समुपासते त्वां करोषितान् किं त्वमभेदकामान् कालेन पादावनि सत्यकामान् अभ्यासयोगेन निगृह्यमाणैः अन्तर्मुखैरात्मविदो मनोभिः मातस्त्वया गुप्तपदं प्रभावात् अन्वेषयन्त्यागमिगं निदानं मूर्ध्ना सददाना मणिपादुके त्वाम् उत्तंसितं वा पुरुषं भवत्या वदन्ति केचित् वयमामनामः त्वामेव साक्षाददितैवतं नः मूर्ध्ना सदा मदस्तात् उपरि च विष्णोः पदेन सङ्घटिताम्
अदवीयसीं विमुक्तेः पदवीम् अवयन्ति पादुके भवतीं मूर्ध्ना सदा मदस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीम् अवयन्ति पादुके भवतीं इति श्री कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यसगदिषु श्रीरङ्गनाथपादुकासहस्रे प्रभाववत्तति तृतीया कवितार्किकसिंहाय कल्याणगुणशालिनी